निवेदनं करोमि अग्रे अस्माकं अस्याः सभायाः अध्यक्षमहोदयाः वर्तन्ते ये स्वयमेव अत्रत्य ऐतिह्यम् अपि वर्तन्ते एवं च भविष्यत्वेन अपि वर्तन्ते अतः तेषु मम प्रार्थना कृपया मार्गदर्शनं कुर्वन्तु सम्मान्याः अध्यक्षवर्याः सा दृष्टिः एव अत्र भवति श्रीनिवास सदाशिवसमारंभा शंकराचार्य मध्यमा अस्मदाचार्य पर्यंता वंदे आदरणीय केन्द्रीय संस्कृत विश्वविद्यालय से कुलपति श्रीनिवास वक्री महाभाग उपस्थितावय पाठक महाभाग पाठक महाभाग शर्म महाभाग अभी चाहिए मुख्यवक्तूपेण उपस्थिता अस्मक श्रद्धेय विद्यालय काम महाभाग पूर्वोक्ता पूर्वश्रोता संप्रत्य सांप्रतम वक्त उक्त मुसलपाणिना माघीय वचन माघकवे वचन वर्त है दिनेश कामत महोदय से ऊर्जस्वी प्रभावी अभी चर्वसंग्रहात्मक उपन्यासान अथवा कथातर कसि कथनीय किंचित नूनमेव अवशिष्य अतः ते दिवारात्रं सप्ताहे सप्तदिनानि यावत् एतत् चिन्तनमेव कुर्वाणाः भवन्ति अतः तेषां प्रज्ञा किञ्चित् परिस्फुरन्ति भवति वयं तु समये आगते किञ्चित् प्रज्ञां तत्र दृष्टिं दत्वा समये गते पुनः अन्यकार्याणि कुर्मः इति विशेषस्तु वर्तते भविष्यशब्दस्य कथमपि निर्वहणं तु आचार्यः करिष्यामि इत्युक्तवन्तः अतः वयमपि भविष्यमित्येव स्वीकरोमि मम भाषा अथवा भविष्यदिति स्वीकरोमि तर्हि भविष्यमित्येव ममापि बुद्धौ अयमेव विचारः आगतः भविष्यं संस्कृताश्रितम् इत्यत्र सौभाग्यवशेन वर्खेडीमहाभागाः भारतस्य भविष्यं संस्कृताश्रितमिति न लिखितवन्तः यतः भारतस्य भविष्यं संस्कृताश्रितमिति कथने बहूनां वैमित्यमपि तत्र भवितुमर्हति सपद्येव वैमित्यं भवितुमर्हति अत एव खलु इदानीं जातमात्रशिशुं वयं यथा खलु तेलुगु तमिळ् कन्नड मराठी गुजराती गन्धमापि तस्य उपरि न भवति तथा मातर एव आङ्ग्लभाषां शिक्षयन्ति माता एव शिक्षणं करोति अस्माकं मम गृहे सर्वेषाम् अस्माकं गृहे अत्र कापि अविज्ञातं किमपि तत्त्वं नास्ति माता च पिता च स्वयमेव मम्मी डैड अथवा ए बी सी डी इत्येव आरभन्ते सा परम्परा गता आन्ध्रेषु एका विशिष्टपरम्परा आसीत् यां परम्पराम् अस्माकं सर्वेषां महापूज्यपादाः काञ्ची कामकोटिपीठाधीश्वरः महास्वामिनः चन्द्रशेखरेन्द्र सरस्वती श्रीपादाः एकवारम् अभिनन्दितवन्तः समग्रभारते अक्षराभ्याससमये केवलम् आन्ध्रेषु वयं पञ्चाक्षर्या एव आरम्भं कुर्मः सा परम्परा कुत्राप्यन्यत्र अस्ति न वा न ज्ञायते अस्ति चेत् आचार्यजनाः अपि नास्ति इत्येव कृतः आ इति न लिखामः प्रथमबालकस्य अक्षराभ्याससमये आ इति तु लेखनीयं खलु तन्न लिख्यते
ओम नमः शिवाय इति पंचाक्षरम् लिख्यते। अपि च पंचाक्षर जापार्थं लेखनार्थं तस्य संस्कारो नास्ति इति कृत्वा तत् तस्य विकृतिं कृत्वा लेखयन्ति। विकारकरणमपि बुद्धिपूर्वकं कुर्वन्ति। कुतः पंचाक्षरी जाप योग्यता नास्ति, अनुपनीतो वर्तते। परन्तु नामकरणक्षणे एव पंचाक्षर्या कारयन्ति केवलम् आन्ध्राः यावद् अहं जानामि। अन्यदेशेषु कथं संस्कारः इति अहम् अधिकं न जानामि। अहम् आन्ध्राः तस्मात् मम संस्कारं जानामि। परन्तु इदानीं किं जातं, तस्मिन् नामकरण दिने अपि ए बि सि डि लेखयन्तः जनाः सन्ति, अस्माकं परिवारेषु सन्ति, केऽपि अस्मान् न निर्बध्नन्ति इदमेवं करोतु इति। कोऽपि इदानीं ब्रिटिश् जनः अस्मान् न निर्बध्नाति, न वा फ्रेञ्च् जनः अस्मान् निर्बध्नाति। वयं स्वयमेव दासभूताः भूत्वा एवं कुर्वाणः स्मः। अपि च सति गवर्न्मेण्ट् शालाः सन्ति, पाठशालाः सन्ति, मातृभाषा माध्यमपाठशालाः सन्ति। पश्यन्तु छात्रसङ्ख्या एव न भवति, तस्य शिक्षकस्य प्रतिदिनं डिप्रेशन्, कुतः अग्रिमसत्रे छात्रः प्रविशति वा न प्रविशति, न प्रविशति चेत् मम पदं गच्छति इति तस्य डिप्रेशन्। संस्कृतज्ञानामपि एषैव स्थितिः। इदानीं विश्वविद्यालयास्सन्ति, छात्राः कुत्र सन्ति? अतः किमर्थं वदामि इत्युक्ते, वयं यद्यपि कटुसत्यं वर्तते, कटुसत्यान्यपि कदाचित् वक्तव्यानि भवन्ति। अस्माकं सर्वेषां मनसि एषा भावना वर्तते, भारतस्य समग्रं भविष्यं केवलम् आङ्ग्लभाषाश्रितं वर्तते, टेक्नालजि आश्रितं वर्तते, विज्ञानाश्रितं वर्तते। सत्यं, टेक्नालजि आश्रितं तु वर्तते, विज्ञानाश्रितं वर्तते, तत्र वैमत्यस्य प्रसङ्गोऽपि नास्ति। परन्तु तर्हि किमर्थं संस्कृतम् आयम्? अहमपि आजीवनमिदमेव प्रश्नम् आत्मानं प्रति प्रच्छन्नेव आसम्। किमर्थं वस्तुतः संस्कृतं नास्ति चेत् किं नष्टं विचारयन्ति एकवारं। तर्हि भविष्यं संस्कृताश्रितमिति कथं वदामः? मानवताय मानवजातेः भविष्यं, यदि मानवजातिः भूमण्डलेऽस्मिन् जीवितुमिच्छति, वर्धितुमिच्छति, सुखमनुभवितुमिच्छति, तर्हि संस्कृतम् एव आवश्यकं। संस्कृते तस्य कस्यापि प्रयोजनं न, टेक्नालजि इत्यस्य प्रयोजनं न, विज्ञानमित्यस्य प्रयोजनं। परन्तु मानवः मानवत्वेन यदि जीवनं कर्तुं कदाचिदपि कस्मिन्नपि भूखण्डस्य कोणे प्रभवति चेत्, इच्छति चेत्, तस्य कृते संस्कृतं तु आवश्यकमिति इदानीं वयमपि प्रायः ज्ञातवन्तः। अस्मदपेक्षया इतरदेशीयाः जनाः बहु ज्ञातवन्तः। अत एव यथा कामतमहाभागः उक्तवान्, आयुर्वेद कान्फरेन्स् दुबै मध्ये जायमानमस्ति, अहं स्वयम् अध्यक्षः आसन्, यत्र सप्ततिदेशेभ्यः संस्कृतज्ञाः आगत्य संस्कृतविषये विचारं कुर्वाणाः आसन्। तत्र अहमपि उपस्थितः एव आसम्, अध्यक्षोऽपि तस्य संस्थानस्य आसम्। अपि च भवतां सर्वेषां तालपत्रं पाण्डुलिपि पेरिस् मध्ये हेड्क्वार्टर्स् वर्तते। अपि च चतुर्वारम् अहं विश्वसंस्कृतसम्मेलनस्य अध्यक्षः आसम्, यत्र न्यूनाधिकभावेन सप्ततिदेशेभ्यः भागिनः आगत्य पत्राणि कृतवन्तः भारतात् बहिः सप्तति। किमर्थमेवम् इत्युक्ते, भविष्यं संस्कृताश्रितं। भविष्यं कस्य? न भारतीयस्य, न जर्मन् जनस्य, न अमेरिकाजनस्य, किन्तु मानवजाति। न केवलं मानवजातेः, प्राणिमात्रस्य, प्राणिमात्रस्य भविष्यं संस्कृते आश्रितं वर्तते। इदं तु सत्यम्। अद्य नास्ति चेत् तस्य अद्य न जानन्ति चेत् श्वः ज्ञास्यन्ति, इदमिदानीं ज्ञानमपि जायमानं वर्तते। पाण्डुलिपिविषये प्रस्तावम् अकरोत् कामत् महाभागः। सर्वाधिकपाण्डुलिपिमुद्रणानि, प्रशस्तानि, अत्यन्तमहत्त्वपूर्णानि भारतात् बहिः अभारतीयैः कृतानि वयं पठन्तः स्मः।
वेदः भवतु मनुस्मृतिः भवतु धर्मशास्त्रग्रन्थाः भवन्तु काव्यनाटकादिकं भवतु इदानीमपि प्रशस्त मातृकाश्रित मुद्रणानि भारतात् बहिर्जातानि भारते मम शैली कथम आगच्छति अहम कथम सुखेन जीवेयम् इत्येतदेव अस्माकं वस्तुतः संस्कृत विषये प्रेम नास्ति एक लघु प्रकरणम् आरब्धमासीत् संस्थाने एव तदपि मध्ये विघृतं वेङ्कटेश्वरमूर्तिः अत्र वर्तते त्रयोदश चतुर्दश पञ्चदश ग्रन्थाः बहिरागताः अनन्तरं नामापि न श्रूयते ताळपत्रग्रन्थप्रकाशनयोजना इति एका योजना आरब्धा यावत् शक्ति मम कार्यकाले त्रयोदश चतुर्दश पञ्चदश किमपि आसीत् मूर्तिः जानाति अधिकम् अनन्तरं नामापि न श्रूयते अनन्तरं नागतमित्येव कथयन्ति ताळपत्रग्रन्थस्य प्रकाशनेन किं जातं सभायां किञ्चित् ददामि चेत् शाल् सम्मानम् अपि च किञ्चित् मां सर्वे ज्येष्ठं कथयन्ति संस्पर्शं कुर्वन्ति एतदपेक्षया अपेक्षितं किमपि अस्ति एतदपेक्षया अपेक्षितम् नास्ति इत्येव अहं मन्ये इदमेव खलु जन्मनः सार्थक्यं वर्तते अतः इदमपि एतत् सर्वम् अस्माभिः अवगन्तव्यं परन्तु एकं मानवमात्रस्य जीवनं कथं भवेत् कदा उत्थातव्यं किं धर्तव्यं किं भोक्तव्यं किं वक्तव्यं कथं व्यवहर्तव्यं धर्मः कः अधर्मः कः धर्माधर्मो अस्मदर्थं न विश्वस्य श्रेयसे कल्पितो अतः विश्वश्रेयः काव्यमिति काव्यस्यापि विश्वश्रेयसः प्रयोजनं केवलं भारतीयेन संस्कृतज्ञेन दृष्टम् अहं चालेञ्ज् करोमि विश्वश्रेयः काव्यमिति कोऽपि आङ्ग्लभाषायां वा जर्मन् भाषायां वा कोऽपि महाकविः गथेऽपि उक्तवान् चेत् कोट् कुर्वन्तु अहं स्वीकरोमि मम वचनम् उपसंहर विश्वश्रेयः काव्यमिति वयमेव उक्तवन्तः काव्यमपि यत् उल्लासाय आनन्दाय निर्मीयमाणं काव्यमपि विश्वश्रेयसे भवेत् इति कल्पना केवलं संस्कृतज्ञः एव कर्तुं शक्नोति अन्यः कोऽपि कर्तुं न शक्नोति ते तु केवलम् एण्टर्टैन्मेण्ट् पश्यन्ति ते तु तत्र आनन्दञ्च रसञ्च पश्यन्ति रसं वयमपि पश्यामः परन्तु रसस्योपरि विश्वश्रेयः काव्यम् अत एव कः किं प्रताप किमुक्तवान् पुण्यश्लोकस्य चरितम् उदाहरणमर्हति पुण्यश्लोकस्य चरितम् उदाहरणमर्हति एषा कल्पना केवलं संस्कृतज्ञः कर्तुं शक्नोति यस्य कस्यापि जनस्य उदाहरणं चरितम् उदाहरणमर्हति इति तत्रापि एण्टर्टैन्मेण्ट् वर्तते एण्टर्टैन्मेण्ट् विषये इदानीं विचार एव नास्ति अस्मदपेक्षया एण्टर्टैन्मेण्ट् अधिकं दातुमपि कोऽपि न शक्नोति अत एव महाकविः गते अपि शाकुन्तलं दृष्ट्वा चकितः आसीत् एतादृशं किमपि रसखण्डं भवितुमर्हति किं प्रपञ्चे इति तस्य वचनानि पठन्ति चेत् नेत्राभ्यां जलमेव अश्रुप्रवाहः एव भवति तावद्दूरम् आनन्दितः अभवत् शाकुन्तलां दृष्ट्वा तर्हि वयम् इतः रसं ततः श्रेयः इतः जीवनं ततो धर्मः जीवनमपि वयमेव शिक्षितुं शक्नुमः अभ्युदयं विना निःश्रेयसं नास्ति भारते यत्र कुत्रापि वदामः अभ्युदयनिःश्रेयसौ इति वदामः न तु निःश्रेयसौ सन्न्यासधर्म एव अस्माकं धर्म इति वयं कदापि नोक्तवन्तः अभ्युदयः प्रथमं वर्तते एवञ्च अभ्युदयस्यापि वयं निर्वाहकाः श्रेयसः अपि वयं निर्वाहकाः एतादृश उभयविधसामरस्यं समग्रं यत्र कुत्रापि द्रष्टव्यं चेत् केवलं संस्कृते एव द्रष्टुं शक्यते अन्यत्र बहु अस्ति अहं नास्ति इति न वदामि अतः मानवस्य मानवजातेः मानवत्वेन अभिवर्धनार्थम् अपि च अभिवृद्ध्यर्थम् अपि च सह जीवनार्थम् इदानीं संस्कृतस्य भविष्यं तु वर्तते एतत् श्रुत्वा अस्माभिरपि बहु किञ्चित् करणीयम्
अस्माकं मित्रवर्याः ग्रामटिका विचारं कृतवन्तः पूर्वम् अन्तेवासिनः इति तदर्थं तैत्तरीयोपनिषदि प्रार्थने कृतः आवायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा अप्रमायन्तु ब्रह्मचारिणः स्वाहा इति होमः क्रियमाणमासीत् किमर्थम् आचार्यः मम सकाशे अधि पठितृजनाः आगच्छन्तु इति होमः प्रार्थना होमञ्च प्रार्थनाञ्च कुर्वन्नासीत् पूर्वम् इत्युक्ते एषः क्लेशः तदानीमपि आसीत् केवलं यू जी सी नासीत् धनं दातुं तावदेव अतः तदानीमपि क्लेशस्तु आसीत् परन्तु इदानीम् अन्तेवासिनः सरलाः यथा ग्रामटिका स्वर्गग्रामटिका विरुन्धन वृथोच्छुनैः किमेव भुजैः इति ग्रामटिका शब्दं स्वीकृतवान् आचार्यः वर्तते तद्वत् इदानीं ग्रामटिका जाता समग्रविश्वं तर्हि रत्नमोहनः किमपि सूचयति तर्हि तत्र ग्रामटिकायां ग्रामटिका जाता इदानीम् अन्तेवासिनः सरलाः तर्हि पाठयन्तु हस्ते खलु वर्तन्ते अन्तेपि न समीपमपि न भवदीयच्छात्रः भवद्हस्ते भवति भवान् तस्य हस्ते भवति कः चमत्कारः इदानीम् अन्तेवासिपदमपि परिवर्तयति अलुक्षमासकथा इति कथमिति भवन्तः निर्वहन् तर्हि किमर्थं वयं वदामः इत्युक्ते अवश्यं विश्वस्य मानवजाते भारतीयसन्तते भारतदेशस्य च भविष्यं तु संस्कृताश्रितमेव वर्तते अत्र सन्देहः अणुमात्रोऽपि नास्ति यदा खलु यावत्पर्यन्तं संस्कृतस्य उत्थानं पूर्णरूपेण न भवति तावत्पर्यन्तं वयम् एतस्मिन् अन्धकारे दन्द्रम्यमाणा एव भविष्यामः अन्धा इव दन्द्रम्यमाणा भवामः परन्तु तावता विज्ञानं वा अन्यद्वा तिरस्करणीयम् आङ्ग्लभाषा वा तिरस्करणीया इति तु न चिन्तनीयं यतोहि व्यवहारपक्षे तु सर्वं तदपि आवश्यकम् अतः कश्चन उपायः इदानीम् अस्माभिः आलोचनीयो वर्तते यत्र आङ्ग्लविज्ञानटेक्नालजि सैन्स् इत्यनेन सह एतासां संस्कृतभाषायाः अपि यथा समप्राधान्येन वयं मेलयितुं शक्नुमः तर्हि गङ्गया सह यमुना सङ्गता भवति तदानीं त्रिवेणी सङ्गमो भवति सर्वार्थसिद्धिस्तत्त्वो भविष्यति इति उक्त्वा अहं विरमामि।